छन्दोभ्योऽमृत समेन्द्र अमृतस्य देवधारण शरीरं मे जुवामि मधुमत्तमा कर्णाभ्यां ब्रह्मणा गोपाय श्री भगवान पांडुरंग परमात्मा, श्री ज्ञानोबराय जगद्गुरु तुकाराम महाराज, शांति ब्रह्म एकनाथ महाराज, आदि गुरु श्री शंकराचार्य इत्यादि सब संतों के अलौकिक हेतु के अकारण करुण ऐसे कृपा से ब्रह्मसूत्र से तृतीय अध्याय से तृतीय पाद से अस्माकं विचार प्रचलन अस्ति। तत्रापि एकविंशत्यधिकरणस्य विचारम् अद्य वयं करिष्यामः। तर्हि तत्र आदौ अधिकरणसारं पश्यन्तु। नारायण पिबन्तौ द्वा सुपर्णेति द्वे विद्ये अथवैकता भोक्तारौ भोक्तृभोक्ताराम् इति विद्ये उभे इमे पिबन्तो भोक्तृभोक्तारा अग्रे वेत्युक्तं हि समन्वये यत्ता प्रत्यक्ष विज्ञानात् यत्ता प्रत्यभिज्ञानात् विद्यैका मन्त्रयोर्द्वयोः द्वौ मन्त्रौ स्तः एकः मन्त्रः द्वा सुपर्णा सयुजा सखाया समानं वृक्षं वर्षस्वजाते तयोरन्यविपुलं स्वाद्वत्यनश्नन्यो अभिचाकश्यते अथ च कठोपनिषदि पठितः मन्त्रार्थं पिबन्तौ अथ च कठोपनिषदि पठितः मन्त्रः शृण्वन्ति किम् ऋतं पिबन्तौ सुकृतस्य लोके वां प्रविष्टौ परमे परार्धे छाया तपो ब्रह्मविदो वदन्ति पञ्चाग्नयो ये च त्रिनाचिकेताः। एतरि द्वयोः मन्त्रयोः अर्थभेदः अस्ति अथवा एकः एव प्रतिपाद्यः इति पृच्छन्ति। अत्र पृष्टं द्वा सुपर्णा सयुजा सखाया है न इति अनयोर द्वयोः मन्त्रयोः पिबन्तौ द्वा सुपर्णा इति द्वे विद्ये स्तः अथवा एकता अथवा एका एव विद्या अस्ति। पूर्वपक्षिवत्ति भोक्तारौ एकत्र पिबन्तौ इति अनेन भोक्तृत्वम् उभयत्र प्रतिपादितम्। द्वा सुपर्णा इत्यत्र तयोरन्यपिपलं स्वादो अस्ति अन्यः अनश्नन् केवलं पश्यति एव। अर्थात एकत्र द्वयोः भोक्तृत्वं प्रतिपादितम् एकत्र एकस्यैव भोक्तृत्वम् एकस्य च अभोक्तृत्वं प्रतिपादितम्। अतः इति प्रतिपादन भेदात् इमे द्वे विद्ये स्तः इति ज्ञायते। पृथक् पृथक् एते विद्ये स्तः। सिद्धान्ति वदति पिबन्तौ भोक्तृभोक्तारौ इति उक्तं हि समन्वये। पिबन्तौ इत्यस्य अर्थः विवर्तते भोक्तृभोक्तारौ इति प्रतिपादितं समन्वय अध्याये।
इयत्ता प्रत्यभिज्ञानात् अर्थात् इयत्ता अर्थात् द्वयवत्ता एतस्याः प्रत्यभिज्ञानावत् अपि द्वयोः मंत्रयोः एका एव विद्या अस्ति भिन्ना भिन्ना विद्या नास्ति इति प्रतिपादयिष्यन्ति पश्यन्तु भाष्यम् द्वा सुपर्णा सयुजा सखाया समानं रक्षं परिशस्वजाते द्वा इत्यत्र द्वा सुपर्णा सयुजा सखाया इत्यत्र सर्वत्र छान्दसः द्वितीयायाः लुक् अभूत् इति ज्ञातव्यम् तर्हि अर्थः भवति द्वौ सुपर्णौ शोभनपर्णवन्तौ सयुजौ सह सयुज सखायो ये साथ चलने वाले दो मित्र हैं। समानम वृक्षम परिशस्व जाते समानम वृक्षम समान वृक्ष में ये रहते हैं देह में तयोरन्य तयो द्वयो एक अन्य पिप्पलम स्वादु पिप्पलम अत्ते अर्थात कर्म भोग फलम भुंक्ते अन्य अनश्नन अभिचाक्षति अन्य केवलम तस्य उपभोगम अकुर्वन् केवलम पश्यति इति उक्तम् इति आध्यात्माधिकारे मंत्रम आथर्वणिकाः श्वेता श्वतराश्च पठन्ति अध्यात्माधिकारे आत्मन या अध्यात्म विषय विद्या तस्मिन् प्रकरणे तस्याः प्रकरणे अर्थ आथर्वणिकाः ये अथर्ववेदस्य अध्येतारः ते एतं मन्त्रं पठन्ति श्वेता श्वतराश्च एत श्वेता श्वतरं पठन्ति ते अपि एतं मंत्रं पठन्ति अर्थात श्वेता श्वेतरोपनिषद में और मुंडक इन दोनों में भी इस मंत्र का पाठ है तद्वत् कटशाखिना पठन्ति वृदं विबन्तौ सुकृतस्य लोके गुहां प्रविष्टौ परमे परार्धे छाया तपो ब्रह्मविदो वदन्ते पंचाग्नयो ये चतुर्णाचिकेताः सुकृतस्य लोके दो सुकृतस्य स्वयं कृतस्य गुहां प्रविष्टौ द्वौ सुकृतस्य ऋतं पिबन्तः ये जो सुकृत है कर्मफल है उसका कर्म का फल सुष्टु कृतम इति सुकृतम तस्य सुकृतस्य कर्मणः ऋतम अर्थात फलम पिबन्तौ फल का पान करने वाले परमे परार्धे प्रविष्टो परम परार्ध में ये प्रविष्ट हो चुके हैं छाया तपो ब्रह्मविदो वदन्ति ब्रह्मवेत्ता उसको छाया और आतप कहते हैं पंचाग्नयो ये त्रिणाचिकेता और जो त्रिणाचिकेत पंचाग्नि विद्या का चयन करने वाले हैं वे भी कहते हैं तर्हि अत्र संदेह भवति किमत्र विद्यैकत्वमुत विद्यानानात्वमिति संशयः अत्र उभयत्र एकैव विद्या अस्ति अथवा भिन्ना भिन्ना विद्या वर्तते विद्यायाः नानात्वमिति वर्तते इति संदेहः अत्र अस्ति संदेहानन्तरं किं तावत् प्राप्तम् उभयोर्मध्ये किं प्राप्तम् इति शङ्कायां पूर्वपक्षी वदति विद्या नानात्वम् अत्र विद्या नानात्वं वर्तते एका विद्या नास्ति विद्या नाना अस्ति प्रश्नः कुतः पूर्वपक्षी उत्तरं ददाति विशेष दर्शनात् उभयोर्मध्ये विशेषस्य भेदस्य ज्ञानं भवति अतः इयं विद्या भिन्ना भिन्ना कथं द्वा सुपर्णा इत्यत्र द्वेकस्य भोक्तृत्वम् एकस्य भोक्तृत्वम् है ना दृश्यते
एकस्य च अभोक्तृत्वं दृश्यते द्वासुपर्णा सयुजा सकया इत्यस्मिन् मन्त्रे एक एव भोक्ता वर्तते अपरश्च अभोक्ता भोक्ता नास्ति एकस्य अभोक्तृत्वं दृश्यते। पुनः अन्य मंत्र ऋतं पिबन्तौ इत्यत्र उभयोरपि भोक्तृत्वमेव दृश्यते द्वयोरपि भोक्तृत्वं दृश्यते द्वौ अपि भोक्तारौ एव इति अत्र ज्ञायते। तद् वेद्यरूपं विद्यमानं विद्यां विन्द्यात् वह वेद्य स्वरूप वेद को प्राप्त होता हुआ विद्या को भी भिन्न करता है। इति एवं प्राप्ते इथम प्राप्ते सति सिद्धांति वदति ब्रवीति विद्येकत्वमिति सिद्धांति ब्रवीति विद्येकत्वमिति विद्या एका एव अस्ति इति सिद्धांति वदति। पुरपक्षे पुनः शंकते ननु दर्शितो रूप भेदः मया। अच्छा कुतः कुतः यतः उभयोः अपि अनयोः मंत्रयोः यत् परिच्छिन्नं द्वत्वपेतं वेद्यरूपम् अभिन्नम् आमनन्ति यतः यस्मात् कारणात् उभयोः अनयोः उभयोः अपि मंत्रयोः अनयोः उभयोः मंत्रयोः एतौ यौ द्वौ मंत्रौ तयोः यत्ता परिच्छिन्नं यत्तया परिच्छिन्नं द्वित्वोपेतं द्वित्वेन युक्तं वेद्यरूपम् अभिन्नम् आमनन्ति। अतः द्वयोः अपि मंत्रयोः इयत्तया परिच्छिन्नम् इयत्ता अर्थात इतना एता से परिच्छिन्न अर्थात इयत्ता कति द्वित्वोपेता अर्थात द्वित्वेन युक्तम उभयत्र वेद्यस्य स्वरूपम वर्तते। वेद्यार्थात नैव विषयस्य विषयस्य स्वरूपम उभयत्र ज्ञान विषयः द्वित्व संख्या युक्तः एव। प्रथम मंत्रे अपि द्वौ एव ज्ञेयौ द्वितीय मंत्रे अपि द्वौ एव ज्ञेयौ। अतः वेद्यस्य इयत्ता परिच्छिन्ना अतः अत्र एकमेव रूपमस्ति विद्या एका एव अस्ति इति वक्तव्यम्। तर्हि पूर्वपक्ष वदति ननु सूत्रम् अवशिष्टं भो चलन्तु गृह्णीम यद आमननात् तदेव इयत् इतना इयत्तायाः कथनात् अत्र विद्येकत्वमेव अस्ति तस्यैव अर्थं वर्तते वेद्यरूपम् आमनन्ति तावत् इयत्तायाः किन्तु तत्र साक्षात् पदं गृहीत्वा कथनं न दृश्यते। इयत्तायाः कथनात् विद्या एका एव अस्ति परन्तु कुतः तावत् न ननु दर्शितो रूपभेदः ननु अहो मया इतः प्राक् रूपस्य भेदः प्रदर्शितः रूपभेदात् विद्याभेदः भवेद्वित्वं सर्वत्र यदि द्वित्व इयत्ता एव वर्तते तया इयत्ताया एव तु न चलति तत्र यत् वेद्यं तस्य भेदः यदि स्यात् तर्हि विद्या भिन्ना भिन्ना इति वक्तव्यमेव। तस्मात् कारणात् रूपभेदः प्रदर्शितः कथं विद्या एका सिद्धान्ते वर्तते न इति उच्यते। एतत् सम्यक् न अस्ति। कस्मात् उभावपि यतो मंत्रौ जीव द्वितीयं जीवत् जीवत् जीव द्वितीयं ईश्वरं प्रतिपादयतो न अर्थान्तरम्। द्वावपि यतो मंत्रौ है ना एकः जीव द्वितीयम् ईश्वरं प्रतिपादयतः
न अर्थांतरम प्रतिपादयत भिन्नार्थम न प्रतिपादयत प्रतिपादनम भिन्नार्थस्य प्रतिपादनम न कुरुतः द्वौ सुवर्णौ इत्यत्र तावत् द्वा सुवर्णा सयुजा सखाया समानं रक्ष परिशस्व जाते इत्यत्र आदौ अनश्नन् अन्यो अभिचाकशीति इति अशनायाद्यतीतः अन्यः अनश्नन् भोगम अकुर्वन् केवलम अभिचाकशीति अर्थात केवलम पश्यति इति अशनायाद्यतीतः परमात्मा अशनात् अशनाया इत्यादिभ्यः भिन्ना परमात्मा अस्ति इति प्रतिपाद्यते। अर्थात केवल आशना आशनाया इति पदेन सर्वधर्म वर्जितः तद्य भिन्ना अर्थात सर्वधर्म वर्जितः परमात्मा अस्ति इति प्रतिपाद्यते। वाक्य शेषेपि शेष वाक्य अर्थात अवशिष्ट वाक्य अंतिमे वाक्य अवशिष्टे शेष अर्थात उक्तादन्यः शेष यावद् वाक्यम् उक्तम् तस्मात् अवशिष्टं वाक्यम् अन्यत् नैव अवशिष्टं वाक्यं शेष वाक्यं तो वाक्यस्य शेषे स एव प्रतिपाद्यमानः दृश्यते परमात्मा एव प्रतिपादनस्य विषयः दृश्यते। जुष्टम यदा पश्यति अन्यम ईशम अस्य महिमानम जुष्टम अदा सेवितम यदा पश्यति अन्यम ईशस्य ईशम अस्य महिमानम इस ईश्वर का महिमा जब देखता है इति शेष वाक्य ईश्वरस्यैव परमात्मनः एव नियत्वेन प्रतिपादनं कृतम्। ऋतं पिबन्तौ इत्यत्र तु जीवे पिबति जुष्टम अर्थात जुषि प्रीति सेवनयोः जुष्टम सेवितं परमात्मनः स्वरूपम् ईशम् ऋतं पिबन्तौ इत्यत्र तु जीवे ऋतं पिबन्तौ इति अस्मिन् मन्त्रे तु जीवे पिबति अशनायाद्यतीतः परमात्मापि साहचर्यात् क्षत्रियन्यायेन पिबति इति उपचर्यते। यत एकः ईश्वर एव पिबति तर्हि ऋतं पिबन्तौ इत्यत्र द्वौ पिबतौ किमर्थं पिबन्तौ इति द्विवचनं प्रदर्शितं वदति जीवे पिबति सति केवलं जीव पिबति किंतु आशनायाद्यतीतः परमात्मा अपि साचर्यात् पिबति इति उक्तं। कथं क्षत्रियन्यायेन यदि कश्चन 10 जनाः सन्ति तत्र 5 छत्रधारिणः पंच छत्राधारिणः छत्रधारणं न कुर्वन्ति तर्हि सर्वेषां कृते एकैव शब्दस्य प्रयोगः भवति क्षत्रिणो यान्ति। तत्र क्षत्रिणो यान्ति इत्यत्र यथा साहचर्यात् क्षत्रिणः इति प्रयोगः दृश्यते तद्वत् अत्रापि साहचर्यात् पिबन्तौ इति रूपं द्रष्टव्यम्। परमात्म प्रकरणं हि एतच्च परमात्मनः प्रकरणम् अस्ति अन्यत्र धर्मात् अन्यत्र अधर्मात् इति उपक्रमात् तद्विषयः एव तद्विषय एव च अत्रापि वाक्यशेषो भवति। तद्विषयः एव अर्थात् परमात्म विषयः कः एव वाक्यशेष अत्र वाक्यशेषः भवति वाक्यशेषः अस्ति यसेतुर्जनानाम् अक्षरं ब्रह्म यत्परं क्वां प्रविष्टौ आत्मानो इत्यत्र च एतत् प्रपञ्चितम्। यः ईजानानां सेतु ईजानानाम् अर्थात् यज्ञं कुर्वाणानां सेतु वर्तते।
अक्षरं ब्रह्म यत्परम यत् अक्षरं परमं ब्रह्म वर्तते तत् एतेषां सेतु मर्यादा गुहां प्रविष्टवात्मानौ हि इत्यत्र एतत् प्रपञ्चितम् एतस्यैव गुहां प्रविष्टवात्मानौ इति सूत्रे प्रपञ्चः कृतः प्रतिपादनं कृतम् तस्मात् नास्ति वेद्य भेदः तस्माच्च विधेयकत्वम् तस्मात् वेद्य ज्ञेय भेदः नास्ति विषय भेदः नास्ति अतः विद्या एका एव वर्तते ज्ञातम् अपि च त्रिषु अपि तेषु वेदान्तेषु तथा अपि च एतेषु त्रिषु अपि वेदान्तेषु पौरापर्यालोचने पौरापर्यस्य विचारे कृते सति परमात्म विद्या एव अवगम्यते परमात्म विद्यायाः एव ज्ञानं भवति तादात्म्य विवक्षया जीव ब्रह्मणोः अभेद तादात्म्य अर्थात अभेदः अभेदस्य विवक्षया अर्थात वक्तुम इच्छया जीवोपादानं न अर्थांतर विवक्षया अन्य अर्थस्य विवक्षया जीवस्य ग्रहणं न कृतं तयोर्द्वयोर्मध्ये ऐक्यं वक्तव्यं तदर्थं जीवस्य ग्रहणं वर्तते न च परमात्म विद्यायां भेदाभेद विचारावतारो अस्ति इति उक्तम् परमात्म विद्यायां भेदाभेद विचारो अस्ति इति नोक्तम् तस्मात् प्रपञ्चार्थः एव एषः योगः अयं योगः प्रपञ्चस्य कृते विस्तारस्य कृते अस्ति तस्मात् च अधिकधर्मोपसंहारः अधिकस्य अधिकेषां धर्माणाम् उपसंहारः भवति अधिकस्य अधिकानां धर्माणाम् उपसंहारः भवति इति ज्ञेयम् इति एतस्य अधिकरणस्य विचारे सति पुनश्च अपरम् अधिकरणं 22 क्रमाङ्कस्य अधिकरणं प्रारभ्यते अत्र अधिकरणे अपि आदौ अधिकरणसारं पश्यन्तु विद्याभेदोऽथ विद्यैक्यं स्यादुषस्तकहोलयोः समानस्य द्विराम्नानात् विद्याभेद प्रतीयते सर्वान्तरत्वमुभयोरस्ति विद्येकता ततः शंका विशेषणुत्यैद्वी पाठस्तत्त्वमसीति वा अत्र संदेह वर्तते यत् एतस्य अत्र अधिकरणसारं यो न दत्तवान् विद्यैक्यं स्यात् उशस्तकहोलयोः उशस्तब्राह्मणे छान्दोग्ये उशस्तब्राह्मणं कहोलब्राह्मणं च इति द्वे ब्राह्मणे स्तः तर्हि तत्र पृच्छन्ति छान्दोग्य ब्राह्मणयोः विद्यैक्यमस्ति अथवा विद्याभेदः अस्ति परिणमेव नास्ति तर्हि कृतं किमुक्तं विद्याैक्यं वर्तते अथवा विद्याभेदः अस्ति उशस्तविद्या ब्राह्मण कवल ब्राह्मणयोः मध्ये विद्या भिन्ना भिन्ना अथवा एका पूर्वपक्षी किं वदति समानस्य द्विराम्नानात् एक समान वस्तुनः एव द्विवारं कथनात् यदि कश्चन द्विवारम् एकस्य वस्तुनः कथनं न करोति अर्थात् भिन्ना भिन्ना विद्या वक्तव्या अतः विद्याभेदः प्रतीयते उभयोर्मध्ये विद्याभेदः अस्ति इति ज्ञायते तदा पूर्वपक्षी वदति सिद्धान्ति वदति सर्वान्तरत्वम् उभयोरस्ति
उभय मध्ये सर्वांतरत्व कवल विद्यायामपि परमात्मना सर्वांतरत्व मुक्तम उशस्त उशस्त ब्राह्मणे अपि परमात्मना सर्वांतरत्व मुक्तम अतः विद्या एका एव अस्ति। तथा शंका विशेषण उत्यै विशेष शंकायाः निवृत्ति नुति अर्थात निवृत्ति शंका विशेष निवृत्त्यर्थम द्विवारं पाठः वर्तते। यथा तत्त्वमसि इति वाक्यस्य तत्त्वमसि इति वाक्यस्य नववारं पाठः वर्तते तद्वत् अत्र द्विवारं पाठः अस्ति विशेष शंकायाः निवृत्त्यर्थम्। अत्र पश्यन्तु भाष्यं यत् साक्षात् अपरोक्षात् ब्रह्म यः आत्मा सर्वान्तरः इति एवं द्विः उशस्थकवोल प्रश्नयोः नैरन्तर्येण वादसनेयिनः समामनन्ते। यत् साक्षात् अपरोक्षात् ब्रह्म यः आत्मा सर्वान्तरः यद् वाक्ये एतद् वाक्यम् उशस्थ विद्यायाम् अपि वर्तते कवोल प्रश्ने अपि अस्ति। उभयोः प्रश्नयोः एतत् वाक्यं नैरन्तर्येण निरंतर रूपेण वादसने शाखाध्यायिना अर्थात ये बृहदारण्यक उपनिषद पठितारः सन्ति ते आमनन्ति समामनन्ति अर्थात कथयन्ति द्विवारं एतस्य कथनं कुर्वन्ति। तत्र संशयः कः संशयः विद्येकत्वं वा स्यात् विद्यानानात्वं वा इति। अत्र एका एव विद्या अस्ति अथवा विद्या नाना अस्ति विद्या भिन्ना भिन्ना वर्तते। तर्हि पूर्वपक्षी किं वदति विद्या नानात्वमिति तावत् प्राप्तं विद्या एका नास्ति विद्या नाना अस्ति इति आदौ प्राप्तं। तदा वदति किमर्थं कारणं किं विद्या कथं भिन्ना भिन्ना वदति अभ्यास सामर्थ्यात् अभ्यासस्य सामर्थ्यादेव द्विवारं पाठात् तदेव अभ्यास सामर्थ्यं तस्माद् विद्या भिन्ना अस्ति। अन्यथा अन्योनानतिरिक्ते अर्थे द्विरं नानम् अनर्थकमेव नोचेत अन्यथा अर्थात नोचेत नाहीतर यदि कदाचित नोचेत उद्देश्य अन्यथा वक्तव्यम् यदि अन्यथा अस्ति नोचेत वक्तव्यम् अथवा अन्येन प्रकारेण इति अन्यथा अन्य प्रकार स्वीक्रियते तथा अन्यून अनतिरिक्त विषये यः विषयः न्यूनः नास्ति अतिरिक्तः अपि नास्ति तस्मिन् विषये द्विराम्नानम् अर्थात द्विवारं कथनम् अनर्थकमेव स्यात् व्यर्थं स्यात्। तस्मात् कारणात् विद्या भिन्ना अस्ति इति वक्तव्यम्। तस्मात् यथा अभ्यासात् कर्म भेदः यथा दृष्टान्तः येन प्रकारेण अभ्यासात् कर्मण भेदः स्वीक्रियते एवं प्रकारेण अभ्यासात् विद्या भेदः अस्ति इति एवं पूर्वपक्षे प्राप्ते सति सिद्धान्ते आह सूत्रम् अंतराभूतग्रामवत् स्वात्मनः अंतराभूतग्रामवत् स्वात्मनः अंतराभूतग्रामवत् स्वात्मनः किं वदन्ति अंतरा अर्थात आम्नाना विशेषात् वेदस्य कथनस्य समानत्वात् स्वात्मनः आत्मविषयके विद्या एका अस्ति। कथम एतस्य कथनं कृतं कद भूतग्रामवत् सर्वान्तरत्वं तस्यैव संभवति एकस्यैव भूतग्रामवत् सर्वान्तरत्वं न संभवति अथवा भूतग्रामवत् इति
श्रुत्यंतरम निर्दिशति अन्यां श्रुतिं निर्दिशति प्रतिपादयति। पश्यन्तु एतत् भाष्यमेव पठामः। अंतरा आम्नाना विशेषात् उभयोर्मध्ये कथनस्य समानत्वात् विद्या एका अस्ति। स्वात्मनो विद्या एकत्वम्, आत्मविषयक विद्या एका एव वर्तते। सर्वान्तरो हि स्वात्मा, स्वस्य आत्मा सर्वांतर अस्ति, सर्वेषु विद्यते। उभयत्रापि अविशिष्टः पृच्छते। उभयत्रापि समान अस्ति इति पृच्छते। प्रत्युच्यते च तद्विरुद्धम उत्तरमपि दीयते। एकस्य तु भूभूतग्रामवत् न हि द्वौ आत्मानौ एकस्मिन् देहे सर्वांतरौ संभवतः। दो आत्मा एक देह में सर्वांतर नहीं हो सकते। एक कहीं रहेगा, एक कश्चन अन्यस्मिन् स्थाने अपर अन्यस्मिन् स्थाने भविष्यति, सर्वांतरः तु न भविष्यति। अतः उभयोर्मध्ये एकत्वमेव अस्ति इति वक्तव्यम्। तदा हि एकस्य आञ्जसं सर्वांतरत्वम् अवकल्प्येत। तदा एकस्य आञ्जसम् अर्थात् सरलतया सर्वांतरत्वं कल्पितुं शक्यते। एकस्य तु भूतग्रामवत् नैव सर्वांतरत्वं संभवति। भूतग्रामवत् इदानीं भूतसमुदायवत् अर्थात् पंचभूतवत् पंचमहाभूतवत् एकस्य सर्वांतरत्वं न संभवति। यतोहि एक यदि पंचमहाभूतानि सन्ति तर्हि एकं भूतं सर्वांतरम् इति वक्तुं न शक्यते। यतोहि यस्मिन् स्थले पृथ्वी अस्ति तत्र आकाशः नास्ति, आकाशः अस्ति तत्र पृथ्वी नास्ति। अतः एकस्य भूतस्य सर्वांतरत्वं वक्तुं न शक्यते। यथा पंचभूतसमूहे देहे पंचभूतस्य समुदायः यः देहः तस्मिन् देहे पृथिव्याः आपो अन्तरा, पृथिव्याः अन्तरा आपः वर्तते। अद्य तेजो अन्तरं जलात् अन्तः तेजः अस्ति। सत्यपि आपेक्षिक अंतरत्व, या अंतरत्व अंदर होना या आपेक्षिक होने पर भी नैव मुख्यम सर्वांतरत्वं भवति। यथा तत्र मुख्यम सर्वांतरत्वं न संभवति तथा इह अपि ज्ञेयम्। अत्रापि सर्वांतरत्वं मुख्यम न संभविष्यति। अथवा भूतग्रामवद् इति श्रुत्यंतरम निर्दिशति। भूतग्राम की तरह इसके द्वारा दूसरे श्रुति का निर्देश किया जाता है। यथा एको देव सर्वभूतेषु गूढ़ः सर्वव्यापी सर्वभूतांतरात्मा। जैसे एक देव सर्वभूतों में गूढ़ है, सर्वव्यापी है, सभी भूतों का आत्मा है। इत्यस्मिन् मंत्रे इति एतस्मिन् अस्मिन् मंत्रे समस्तेषु भूतग्रामेषु, समस्तेषु अर्थात् संपूर्णेषु, भूतग्रामेषु अर्थात् भूतसमुदायेषु एकैव सर्वांतर आत्मा नयते। एकैव सर्वव्यापक सर्वांतर आत्मा अस्ति इति उच्यते। एवं अनयोरपि ब्राह्मणयोः, इन दोनों ब्राह्मणों में अनयोरपि एनयोः ब्राह्मणयोः अपि किम विद्यैक्यमेव अस्ति एकस्यैव आत्मनः कथनात्। तस्मात् वेद्यैक्यात् विद्यैकत्वम् इति सिद्ध्यति। वेद्यस्य विषयस्य एकत्वात् विद्या अपि एका अस्ति इति सिद्धम्। अन्यथा भेदानुपपत्तिरिति चेत् नोपदेशांतरवत् कहते हैं अन्यथा, नहीं तो
वेद की, यदि इनमें वेद नहीं मानेंगे तो वेद की ही अनुपत्ति होगी, ऐसी पूर्व पक्षी शंका करेगा तो सिद्धांति उत्तर देते हैं चेतना उपदेशांतर्गत दूसरे उपदेश की तरह यहाँ पर भी ये वेद का कथन यानी यह उपदेश सिद्ध होगा। अथ यदुक्तम अनभ्युपगम्य माने विद्या भेदे आमनानम, अनभ्युपगम्य माने अर्थात अस्वीक्रिय माने, अन्यथा इति पदस्य अर्थः वर्तते। अनभ्युपगम्य माने विद्या भेदे अस्वीकृते अन्यथा अर्थात विद्या भेदे अस्वीकृते सति अत्र अन्यथा न लिखितम् किन्तु ध्याने संस्थापयतु कस्य वर्णनं वर्तते। मैं लिखितम् अन्यथा टिप्पणी अन्यथा इत्यस्य अर्थः विद्या भेदः है ना, आम्नान भेदानुपपत्तिः कथन भेदस्य असिद्धि स्यात् तत्परिहर्तव्यम्। पूर्वपक्षी वदति कथन भेदस्य असिद्धि स्यात् तस्य परिहारः कर्तव्यः। अन्यत्र उच्यते अत्र उच्यते अत्र एतत् कथ्यते किं कथ्यते नायं दोषः भवता भेदस्य अनुपत्तिः स्यात् इति भवता यदुक्तं स दोषः न संभवति उपदेशान्तर्वदुत्पत्तेः यथा अन्य उपदेशः तद्वत् एतस्य सिद्धिर् भविष्यति। यथा ताण्ड्येनाम उपनिषदे षष्ठे प्रपाठके ताण्ड्येनाम अर्थात् छान्दोग्योपनिषदे षष्ठे अध्याये स आत्मा तत्त्वमसि श्वेतकेतो इति नवकृत्व अपि उपदेशे न विद्या भेदः भवति। नववारम् उपदेशः वर्तते तर्हि अपि विद्यायाः भेदः न भवति। कथं है ना, एवं यह भी भविष्यति एवं यात्रापि भविष्यति। भूय एवं भगवान न कथंच नवकृत्वा अपि उपदेशे विद्या भेदो न भवति। कथं नवकृत्वा नववारम् उपदेशे कृतेपि विद्यायां भेदः न भवति। उक्तम उपक्रमोपसंहाराभ्याम् एकार्थता अवगमात् उपक्रमोपसंहाराभ्याम् एकस्य अर्थस्य ज्ञानम् उभयोर्मध्ये एकस्य अर्थस्य ज्ञानं भवति तथा विद्या भेदः नास्ति। भूय एव मा भगवान् विज्ञापयतु इति च एकस्य अर्थस्य पुनः पुनः प्रतिपादयितव्यत्वेन उपक्षेपात् भूय एव मा भगवान् विज्ञापयतु पुनः पुनः भवान् मां ज्ञापयतु बोधं कारयतु इति एकस्यैव अर्थस्य एकस्य विषयस्य पुनः पुनः प्रतिपादन इच्छया ईश प्रतिपादयितव्यत्वेन प्रतिपादयनस्य विषयत्वेन उपक्षेपः कथनं वर्तते। आशंकांतर निरासनेन च असकृदुपदेशोपत्तेः अन्यस्य आशंकाया निराकरण द्वारा वारं वारं उपदेशस्य सिद्धिर्भवति। एवं यापि प्रश्न रूपाभेदात् प्रश्न रूपस्य अभेदात् प्रश्नस्य अभेदात् अतो अन्यद आर्तम इति च परिसमाप्ति अविशेषात् अर्थात् समाप्त समानत्वात् प्रश्नापि समान उत्तरमपि समानं वर्तते। अतः उपक्रमोपसंहारो तावद् एकार्थ विषयो दृश्यते। उपक्रमः अपि उपसंहारः अपि उभयत्र एक विषयकौ दृश्यते। यदेव साक्षात् अपरोक्षात् ब्रह्म यदेव साक्षात् अपरोक्षात् ब्रह्म भवति अपरोक्षं ब्रह्म भवति इति द्वितीय प्रश्ने एवकारं प्रयुञ्जानः। द्वितीय प्रश्ने एवकारस्य प्रयोगं कुर्वाणः कहोलः पूर्व प्रश्नगतम् एव अर्थम् उत्तरत्र अनुकृष्यमानं दर्शयति। पूर्व प्रश्ने यह अर्थ वर्तते स एव अर्थ अनुकर्षणं कुर्वाणं दृश्यते। पूर्वस्मिन् ब्राह्मणे कार्य कारण व्यतिरिक्तस्य आत्मनः सद्भावः कथ्यते। पूर्वस्मिन् अर्थात् उषस्थ ब्राह्मणे कार्य कारण व्यतिरिक्तः आत्मा अस्ति इति आत्मनः अस्तित्वम् उच्यते। उत्तरस्मिन् ब्राह्मणे अर्थात् खगोल ब्राह्मणे
तस्यैव आशनाया दि संसार धर्म रहित तत्व उच्यते। पूर्वं कार्यकरण रहितः अपरस्मिन् ब्राह्मणे सर्वधर्म रहितः इति एकार्थत्वोपपत्तिः तस्माद् एका विद्या। एकस्य अर्थस्य सिद्धिर्भवति तस्माद् विद्या एका एव अस्ति इति ज्ञायते। समाप्तम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णमादाय पूर्णमेवावशिष्यते।